ఆదికావ్య సుందరకాండే చతుస్త్రింశత్ సర్గః తస్యాస్తద్వచనం శ్రుత్వా హనుమాన్ హర్యూధవః దుఃఖాద్దుఃఖాభిభూతాయాః సాంత్వముత్తరమబ్రవీత్ అహం రామస్య సందేశాత్ దేవి దూతస్తవాగతః వైదేహీ కుశలీ రామః త్వాం చ కౌశలమబ్రవీత్ యో బ్రహ్మమస్త్రం వేదాశ్చ వేద వేద విదాంబరః సత్వాం దాశరథీ రామః దేవి కౌశలమబ్రవీత్ లక్ష్మణశ్చ మహాతేజః భర్తుస్తేన శరః ప్రియః కృతవాన్ శోక సంతప్తః శిరసా దేభివాదనం సాతయోః కుశలం దేవీ నిశమ్య నరసింహయోః ప్రీతి సంహృష్ట సర్వాంగీ హనుమంతమథాబ్రవీత్ కళ్యాణీ మదగాథేయం లౌకికీ ప్రతిభాదిమా ఏతి జీవంతమానందః నరం వర్షశతాదపి తయా సమాగతే తస్మిన్ ప్రీతిరుత్పాదితాద్భుతః పరస్పరేణ చాలాపం విశ్వస్తౌతౌ ప్రచక్రతుః తస్యాస్తద్వచనం శ్రుత్వా హనుమాన్ హర్యూధవః సీతాయాః శోకదీనాయాః సమీపముపచక్రమే యథా యథా సమీపం సః హనుమానుపసర్పతి తథా తథా రావణం సా తం సీతా పరిశంగతే అహో దుష్కృతమిదం కథితం హి యదస్య మే రూపాంతరముపాగమ్య స ఏవాయం హి రావణః కామశోకస్య శాఖాం సా విముక్త్వా శోకకర్షితా తస్యామేవానవద్యాంగీ ధరణ్యాం సముపావిశత్ హనుమానపి దుఃఖార్తాన్ తాన్ దృష్ట్వా భయమోహితాన్ అవందత మహాబాహుః తతస్తాన్ జనకాత్మజాన్ సా చైనం భయమిత్రస్తా భూయో నైవాభ్యుదైక్షత తం దృష్ట్వా వందమానంతు సీతా శశిభాననా అబ్రవీత్ దీర్ఘముచ్ఛ్వస్య వానరం మధురస్వరా మాయాం ప్రవిష్టో మాయావీ యది త్వం రావణ స్వయం ఉత్పాదయసి మే భూయః సంతాపం తన్న శోభనం స్వం పరిత్యజ్య రూపం యః పరివ్రాజకరూపధృత్ జనస్థానే మయా దృష్టః త్వం స ఏవాసి రావణః ఉపవాసకృశాం దీనాన్ కామరూప నిశాచరా సంతాపయసి మాం భూయః సంతాప్తాం తన్న శోభనం అథవా నైతదేవం హి యన్మయా పరిశంకితం మనసో హి మమ ప్రీతిః ఉత్పన్నా తవ దర్శనాత్ యది రామస్య దూతస్త్వం ఆగతో భద్రమస్తు తే పృచ్ఛామి త్వాం హరిశ్రేష్ఠ ప్రియా రామ కథా హి మే గుణాన్ రామస్య కథయ ప్రియస్య మమ వానర చిత్తం హరసి మే సౌమ్య నదీకూలం యథారయః అహో స్వప్నస్య సుఖత యాహమే వంచిరాహృత భేషిరం నామ పశ్యామి రాఘవేణవలౌకసం స్వప్నేపి యద్యహం వీరం రాఘవం సహ లక్ష్మణం పశ్యేయం నావసీదేయం స్వప్నోపి మమ మత్సరీ నాహం స్వప్నమిమం మన్యే స్వప్నే దృష్ట్వా హి వానరం న శక్యోభ్యుదయః ప్రాప్తుం ప్రాప్తశ్చాభ్యుదయో మమ ఇన్ను స్యాచ్చిత్తమోహోయం భవేద్వా ప్రగతి స్త్రియం ఉన్మాదజో వికారో వా స
स्यादियं मृगतृष्णिका अथवादः महोभ्युन्नादलक्षणः सम्बुद्ध्ये चाहमात्मानम् इमं चापि वनौकसम् इत्येवं बहुधासीत सम्प्रधार्य बलाबलम् रक्षसां कामरूपत्वात् मेलेतं राक्षसाधिपम् एतां बुद्धिं तदा कृत्वा सीता सा तदुमध्यमा न प्रतिव्या जहाराथ मानरञ्जनकात्मजा सीतायाश्चिन्तितं बुद्ध्वा हनुमान् मारुतात्मजः श्रोत्रानुकूलैर्वचनैः तदा तां सम्प्रहर्षयत् आदित्य इव तेजस्वी लोककान्तशशी यथा राजा सर्वस्य लोकस्य देवो वै श्रवणो यथा विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाक् देवो वाचस्पतिर्यथा रूपवान् सुभग श्रीमान् कन्दर्प इव मूर्तिमान् स्थानक्रोध प्रहर्ता च श्रेष्ठो लोके महारथः बाहुच्छायामवश्रद्धः यस्य लोको महात्मनः अपकृष्याश्रमपदात् मृगरूपेण राघवम् शून्ये येनापनीतासि तस्य द्रक्ष्यसि यत्फलम् न चिरात् रावणम् सङ्ख्ये यो वधिष्यति वीर्यवान् रोषप्रमुक्तैरिषुभिः ज्वलद्भिरिव पावकैः तेनाहम् प्रेषितो दूतः तत्सकाशमिहागतः तद्वियोगेन दुःखार्तः सर्वान् कौशलमब्रवीत् लक्ष्मणश्च महातेजः सुमित्रानन्दवर्धनः अभिवाद्य महाबाहुः सत्त्वां कौशलमब्रवीत् रामस्य च सखा देवी सुग्रीवो नाम वानरः राजा वानरमुख्यानां सत्त्वां कौशलमब्रवीत् नित्यं स्मरति रामस्त्वां स सुग्रीवः स लक्ष्मणः दिष्ट्या जीवसि वैदेही राक्षसी वशमागता सचिराद्रक्ष्यसे रामम् लक्ष्मणञ्च महाबलम् मध्ये वानरकोटीनाम् सुग्रीवम् चामितौजसम् अहम् सुग्रीव सचिवः हनुमान् नाम वानरः प्रविष्टो नगरीम् लङ्काम् लङ्घयित्वा महोदधिम् कृत्वा मूर्ध्निपदन्यासम् रावणस्य दुरात्मनः त्वाम् द्रष्टुमुपयातोऽहम् समाश्रित्य पराक्रमम् माहमस्मि तथा देवी यथा मामवगच्छसि विशङ्कात्यजरामेश श्रद्धस्वमदतो मम इत्याशे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे चतुस्त्रिंशत् सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चत्रिंशत् सर्गः तां तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वम् इमं मधुरया गिरा क्वते रामेण संसर्गः कथं जानासि लक्ष्मणम् वानराणां नराणां च कथमासीत् समागमः यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानरा तानि भूयः समाचक्ष्व नमां शोकः समाविशेत् कीदृशं तस्य संस्थानम् रूपं रामस्य कीदृशम् कथमूरु कथं बाहु लक्ष्मणस्य च शंसमे एवमुक्तस्तु वैदेह्य
हनुमान् मारुतात्मजः ततो रामं यथा तत्त्वम् आख्यातुमुपचक्रमे जानन्ति पतदिष्ट्या माम् वैदेहि परिपृच्छसि भर्तुः कमलपत्राक्षी संस्थानं लक्ष्मणस्य च यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षी वदत शृणुतानि मे रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे तेजसादित्यसङ्काशः क्षमया पृथिवी समः बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः रक्षिता जीवलोकस्य स्वजनस्याभिरक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः रामो भामिनिलोकस्य चातुर्वर्ण्यस्य रक्षिता मर्यादानां च लोकस्य कर्ता कारयिता च सः अर्चिष्मानर्चितोऽर्थम् ब्रह्मचर्यव्रते स्थितः साधूनामुपकारज्ञः प्रचारक राजविद्याविनीतश्च ब्राह्मणानामुपासिता श्रुतवान् शीलसम्पन्नः विनीतश्च परन्तपः यजुर्वेदविनीतश्च वेदविद्भिः सुपूजितः धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः विपुलांसो महाबाहुः कम्बुग्रीवः शुभाननः गूढचतुः सुताम्राक्षः रामो देवि जनैः श्रुतः दुन्दुघोषः स्निग्धवर्णः प्रतापवान् समः समः समविभक्ताङ्गः वर्णम् श्यामम् समाश्रितः त्रिस्थिरस्त्रिप्रलम्बश्च त्रिसमस्त्रिषु चोन्नतः त्रिताम्रस्त्रिषु च स्निग्धः गम्भीरस्त्रिषु नित्यशः त्रिवटीमांस्त्र्यवनतः चतुर्व्यङ्गस्त्रिशीर्षवान् चतुष्कलश्चतुर्लेखः चतुष्किष्कुश्चतुःसमः चतुर्दश समद्वन्द्वः चतुर्दंष्ट्रश्चतुर्गतिः महोष्ठहनुनाशश्च पञ्चश्रिग्धोष्टवंशवान् दश पद्मो दश बृहत् त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुः त्रिभिर्व्याप्नोति राघवः सत्यधर्मपरः श्रीमान् सङ्ग्रहानुग्रहे रतः देशकालविभागज्ञः सर्वलोकप्रियं वदः भ्राता च तस्य द्वैमात्रः सौमित्रिरपराजितः अनुरागेण रूपेण गुणाश्चैव तथाविधः तावुभौ नरशार्दूलौ त्वद्दर्शनसमुत्सुकौ वन्तौ महीम् कृत्स्नाम् अस्माभिरभिसङ्गतौ भावेव मार्गमाणौ तौ विचरन्तौ वसुन्धराम् ददर्श दुर्मृगपतिम् पूर्वजेनावरोपितम् ऋष्यमूकस्य पृष्ठे तु बहुपादपसङ्कुले भ्रातृभयार्थमासीनम् सुग्रीवम् प्रियदर्शनम् वयम् तु हरिराजन्तम् सुग्रीवम् सत्यसङ्गरम् परिचर्यास्महे राज्यात् पूर्वजेनावरोपितम् ततस्तौ चीरवासनौ धनुः प्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यम् देशमुपागतौ सतौ दृष्ट्वा नरौ व्याघ्रौ धन्विनौ वानरर्षभः अवप्लुतो गिरेस्तस्य शिखरम् भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः
ayo samibham mameva preshayama sasatvaram tavaham purushavyagrau sukriva vachanat prabhu rupa lakshana sampannau krutanjali rupasthitah tau parijnata tattvardhau maya priti samanvitau prushtamaropya dandesham prapitau purusharshabhau nivedhitau chathatvena sugrivaya mahatmane tayoranyonya sallapat purusham priti rajayata tatastau priti sampannau harishvara nareshvarau parasparakrita ashvasau kathaya purvavrittaya tatasasantvayamasa sugrivam lakshmanagrajah sriheturvalina bhratra nirastamurutejasa tatastvannashajam shokam ramasya klishtakarmanah lakshmano vanarendraya sugrivayanya vedayat sasrutva vanarendrastu lakshmane neritam vachah tadasim nishprabhotyartham grahagrasta ivam shuman tatastvadgatra shobhini rakshasahriyamanaya yanyabharana jalani patitani mahidale tani sarvani ramaya aniya hariyuthapah samhrushta darshayamasuhu gatinduna vidustava tani ramaya dattani mayaivo pahrutani cha svanavastyavakirnani tasmin vigata chetasi tanyanke darshaniyani krutva bahuvidham tava tena deva prakashena devena paridevidham pasyatastani rudataha tamyatascha punah punaha pradipayadda sarathehe tarishokahutasanam shayitam chachirantena dukkhartena mahatmana maya vividhair vakyaihi krichradutthapitah punah tani drushtva mahabahuh darshayitva muhurmuhuh raghavah sah saumitrihi sugrive sanyavedayat satava darshanadarye raghavah paritapyate mahata jvalata nityam agniveva agniparvatah tvatkrute tamanidracha shokaschintacha raghavam tapayanti mahatmanam agniagaramivagnayah tava darshana shokena raghavah pravichalyate mahata bhumikampena महानिवशिलोच्छयः काननानि सुरम्याणि नदीः प्रस्रवणानि च चरन्नरमाप्नोति त्वामपश्यन् नृपात्मजे सत्त्वां मनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ राम सुग्रीवौ उभाव कुरुतां तदा समयं बालिनं हन्तुं तव चान्वेषणं तथा ततस्ताभ्यां कुमाराभ्यां वीराभ्यां स हरीश्वरः किष्किन्धां समुपागम्य वारी युद्धे निपातितः ततो निहत्य तरसा रामो बालिनमाहवे सर्वरक्षहरिसङ्घानां सुग्रीवमकरोत्पतिं राम सुग्रीवयोरैक्यं देव्येवं समजायत हनुमन्तं च मां विद्धि तयोर्दूतमिहागतं स्वराज्यं प्राप्य सुग्रीवः समानीय हरीश्वरान्
तदर्थं प्रेषयामास दिशो दश महाबलान् आदिष्टा वानरेन्द्रेण सुग्रीवेण महौजसा अद्रिराज प्रतीकाशाः सर्वतः प्रस्थिता महीम् ततस्ते मार्गमाणा वै सुग्रीववचनातुराः चरन्ति वसुधां कृत्स्नां वयमन्ये च वानराः अङ्गदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलः त्रिभागबलसंवृतः तेषां नो विप्रनष्टानां विन्ध्ये पर्वतसप्तमे वृषं शोकपरीतानाम् अहोरात्रगणागताः ते वयं कार्य नैराश्यात् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणां त्यक्तुं व्यवस्थिताः विचिन्त्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाध्यपदं देव्याः प्राणां त्यक्तुं समुद्यताः दृष्ट्वा प्रायोपविष्टांश्च सर्वान् वानरपुङ्गवान् भृशं शोकार्णवे मग्नः पर्यदेव यदङ्गदः तव नाशं च वैदेही वालिनश्च वधं तथा प्रायोपवेशमस्माकं मरणं च जटायुषः तेषां न स्वामि सन्देशात् निराशानां मुमूर्षताम् कार्यहेतोरिवायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदर्यः सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृवधं कोपात् इदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्वच निपातितः एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अङ्गदो कथयत्तस्य जनस्थाने महत्वधम् रक्षसा भीमरूपेण कामुद्दिश्य यथा तथम् जटायुषो वधम् श्रुत्वा दुःखितः सोऽरुणात्मजः तां शशंसवरारोहे वसन्तीम् रावणालये तस्य तद्वचनम् श्रुत्वा सम्पादे प्रीतिवर्धनम् अङ्गदप्रमुखास्तूर्णम् ततः सम्प्रस्थिता वयम् विन्ध्यादुत्थाय सम्प्राप्ताः सागरस्यान्तमुत्तरम् त्वद्दर्शनकृतोत्साहाः हृष्टास्तुष्टाः प्लवङ्गमाः अङ्गदप्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीताः त्वद्दर्शनसमुत्सुकाः तथाहं हरिसैन्यस्य सागरं प्रेक्ष्यसीदतः व्यवधूय भयं तीव्रं योजनानां शतं मृगः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसा कुला रावणश्च मया दृष्टः त्वञ्च शोकपरिप्लुता एतत्ते सर्वमाख्यातम् यथा वृत्तमनिन्दिते अभिभाषस्व मां देवी दूतो दासरथेरहम् तं मां रामकृतोद्योगम् त्वन्निमित्तमिहागतम् सुग्रीवसचिवं देवी बुद्ध्यस्वपवनात्मजम् कुशलीता काकुत्स्थः सर्वशस्त्रभृताम्बरः गुरोराराधने युक्तः लक्ष्मणश्च सुलक्षणः तस्य वीर्यवतो देवी भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयमसहायेन चलता कामरूपिणा दक्षिणादिगनुक्रान्त त्वन्मार्गविचयैषिणा दिष्ट्याहं हरिसैन्यानां
त्वन्नाशमनुशोचतान् अपनेष्यामि सन्तापम् तवाभिगमशंसनात् दिष्ट्या हि मम नव्यर्थम् देवि सागरलङ्घनम् प्राप्स्याम्यहमिदम् दिष्ट्या त्वद्दर्शनकृतम् यशः राघवश्च महावीर्यः क्षिप्रम् त्वामभिपत्स्यते समित्रबान्धवम् हत्वा रावणम् राक्षसाधिपम् माल्यवान् नाम वैदेही गिरीणामुत्तमो गिरः ततो गच्छसि गोकर्णम् पर्वतम् केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकविः तीर्थे नदीपते पुण्ये शम्भसाधनमुद्धरत् तस्याहम् हरिणः क्षेत्रे जातो वातेन मैथिली हनूमानिति विख्यातः लोके स्वेनैव कर्मणा विश्वासार्थम् तु वैदेही भर्तुरुक्ता मया गुणाः अचिराद्राघवो देवि त्वामितो नयिता नघे एवम् विश्वासिता सीता हेतुभिः शोककर्षिता उपपन्नैरभिज्ञानैः दूतम् तमवगच्छसि अतुलम् च गता हर्षम् प्रहर्षेण च जानकी नेत्राभ्याम् वक्रपक्ष्माभ्याम् मुमोचानन्दजम् जलम् चारु तद्वदनम् तस्याः ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्तरिवोरुराट् हनूमन्तम् कविव्यक्तम् मन्यते नान्यथेति सा अथोवाच हनूमांस्ताम् उत्तरम् प्रियदर्शनाम् एतत्ते सर्वमाख्यातम् समाश्वसि हि मैथिली किम् करोमि कथा माते रोचते प्रियाम्यहम् हरे सुरे संयति शम्भसाधने कविप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चत्रिंशत् सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षट्त्रिंशत् सर्गः भूय एव महातेज हनुमान् मारुतात्मजः अब्रवीत् प्रश्रितम् वाक्यम् सीतावर्त्ययकारणात् वानरोऽहम् महाभागे दूतो रामस्य धीमतः रामनामाङ्कितम् चेदम् पश्य देव्यङ्गुलीयकम् प्रत्ययार्थम् तवानीतम् तेन दत्तम् महात्मना समाश्वसि भद्रन्ते क्षीण दुःखफलास्यसि गृहीत्वा प्रेक्षमाणा सा भक्तकरविभूषणम् भक्तारमिव सम्प्राप्ता जानकी मुदिता भवत् चारुतद्वदनन्दस्याः ताम्रशुक्लाय देक्षणम् अशोभविशालाक्ष्या राहुमुक्तविमोरुराट् तदस्या श्रीमती बाला भर्तृसन्देशहर्षिता परितुष्टा प्रियम् कृत्वा प्रशशंसमहाकविम् विक्रान्तस्त्वम् समर्थस्त्वम् प्राज्ञस्त्वम् वानरोत्तम एनेदम् राक्षसपदम् त्वयेकेन प्रदर्शितम्
शतयोजन विस्तीर्णः सागरो मकरालयः विक्रमश्लाघनीयेन क्रमता गोष्पदीकृतः महित्वाम् प्राकृतम् मन्ये वानरम् वानरर्षभ यस्य केनास्ति सन्त्रासः रावणान्नाव्यसम्भ्रमः अर्हसे जगमिश्रेष्ठ मया समभिभाषितुम् यद्यसि प्रेषदस्तेन रामेण विदितात्मना प्रेषयिष्यति दुर्धर्षः रामो नस्य परीक्षितम् पराक्रमविज्ञाय मत्सकाशम् विशेषतः दृष्ट्या च कुशली रामः धर्मात्मा सत्यसन्धरः लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः कुशली यदि काकुत्सः किं नु सागरमेघवान् महीम् दहति कोपेन युगान्ताग्निलोकितः अथवा शक्तिमन्तौ तौ सुराणामविग्रहे ममैव तु न दुःखानाम् अस्ति मन्ये विवर्ययः कच्छिन्नव्यधितो रामः कच्छिन्न परितप्यते उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः कच्छिन्न दीनः सम्भ्रामः कार्येषु न मुह्यते कश्चित् पुरुषकार्याणि कुरुते नृपते सः द्विविधम् त्रिविधो कार्यम् उपायमपि सेवते विजिगीषुश्चित् मित्रेषु च परन्तपः कश्चिन्मित्राणि लभते अमित्रैश्चाभ्यभिगम्यते कश्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः कश्चिदाशास्ति देवानाम् प्रसादम् पार्थिवात्मजः कश्चित् पुरुषकारम् च दैवम् च प्रतिपद्यते कश्चिन्न विगतः स्नेहः प्रसादान्मयि राघवः कश्चिन्माम् यस्मान् मोक्षयिष्यति बाधवः सुखानामुचितो नित्यम् असुखानामसूचितः दुःखमुत्तरमासाद्य कश्चिद्रामो न सीदति कौसल्यायास्तथा कश्चित् सुमित्रायास्तथैव च अभीक्ष्णम् श्रूयते कश्चित् कुशलम् भरतस्य च मन्निमित्तेन मानार्हः कश्चिच्छोकेन राघवः कश्चिन्नान्यमनारामः कश्चिन्माम् तारयिष्यति कश्चिदक्षौहिणीम् भीमाम् भरतो भ्रातृवत्सलः ध्वजिनीम् मन्त्रभिर्गुप्ता प्रेषयिष्यति मत्कृते वानराधिपति श्रीमान् सुग्रीवः कश्चिदेष्यति मन्त्रे हरिभिर्वीरैः मृतो दन्तार्हार्थैः कश्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः अस्त्रविच्चारेण राक्षसा
tasya ranam patma samana gandhe maya vina dushyate sokadinam jalakshaye patma vilatamena dharma pade jatya tasya rajyam mataapyaranyam nayata padatim nasidhyasayasya nabhidya sokah kacchitya dhairyam hrudaye karoti nachasya matana pita chananya sneha vishishto stimaya samoda tavatvaham dhuta jivishishayam yavat pravrityam shrunuyam priyasya iti vadevi vachanam mahartham tam vanarendram madurartham utya shrotum punastasya vacho bhiramam ramartha yuktam vidarama rama sitaya vachanam shrutva maruti bhima vikramah shirasyanjali madaya vakya muttaram abravid natva nihastam janite rama kamala lojane tenatvam nana yuktyashu shajimiva purandaraha srutvaiva tuvajo mahyam क्षिप्रमेष्यति राघवः क्षमों प्रकर्षं महतीं हर्यक्षगणसङ्कुलां विष्टम्भयित्वा बाणौघैः रक्षोऽभ्यवरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थः शान्तराक्षसाम् तत्र यद्यन्तरा मृत्युः यदि देवाः सहासुराः स्थास्यन्ति पथि रामस्य सदा नपि वदिष्यति तदादर्शनेनार्ये शोकेन समयुद्धुकः न शर्म लभते रामः सिंहात्मिक इव द्विपः मलयेन च विन्ध्येन मेरुणा मन्दरेण च दन्तुरेण च ते देवि शपे मूलफलेन च यथा सुनयनं वल्गो बिम्बोष्ठं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितम् क्षिप्रम् द्रक्ष्यसि वै देहि रामम् प्रश्रवणे गिरौ शतक्रतुनिवासीनम् नाकविष्टस्य मूर्धनि नमांसं राघवो भुङ्क्ते न चापि मधुसेवते वन्यम् सुविहितम् नित्यम् भक्तमश्नाति पञ्चमम् नैव दंशान्न वशान् न कीटान्न सरीसृपान् राघवोपनयेद्गात्रात् त्वद्गतेनान्तरात्मना नित्यम् ध्यानपरो रामः नित्यम् शोकपरायणः चिन्तयते किञ्चित् स तु कामवशं गतः अनिद्रः सततं रामः सुप्तोऽपि जनरोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते दृष्ट्वा फलं वा पुष्पं वा यद्वान्यः सुमनोहरम् बहुशोहाप्येत्येवम् सशंस्वामभिभाषते सैनित्यम् परिदायमानः त्वामेव सीतेत्यपि
शमानः दृढव्रतो राजसुतो महात्मा तमेव लाभाय कृतः प्रयत्नः सहनाम सङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका शरन्मुखे साम्बुदशेषचन्द्र निषेव वैदेहसुता बभूव इत्यार्षे श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे षट्त्रिंशः सर्गः अथ श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तत्रिंशः सर्गः सीतारद्वचनं श्रुत्वा पूर्णचन्द्रनिभाननः हनुमन्तमुवाचेदं धर्मार्थसहितं वचः अमृतं विषसं सृष्टम् त्वया वानरभाषितम् यच्च नान्यमना रामः यच्च शोकपरायणः ऐश्वर्ये वासु विस्तीर्णे व्यसने वासु दारुणे रक्ष्येव पुरुषं बद्ध्वा कृतान्तः परिदर्शति विधिर्नो नमः संहार्यः प्राणिनां प्लवगोत्तम सौमित्रिं मां च रामं च व्यसनैः पश्य मोहितान् शोकस्यास्य कदापारं राघवो धियमिष्यति प्लवमानः परिश्रान्तः अतलो सागरे यथा राक्षसानां वधं कृत्वा सोलयित्वा च रावणं लङ्कां मूलितां कृत्वा कदा दक्षयिमां बलिः सवाक्यस्वरस्येति यावदेव न पूर्यते अयं संवत्सरः कालः तावद्धि मम जीवितम् वर्तते दशमो मासः द्वौ शेषौ प्लवङ्गम रावणेन नृशंसेन समयो यः कृतो मम विभीषणेन प्राक् मम निर्यातनं प्रति अनुनीतः प्रयत्नेन न च तत्कुरुते मतिम् मम प्रतिप्रदानं हि रावणस्य न रोचते रावणं मार्गते सङ्ख्ये मृत्युकालवशं गतं ज्येष्ठा कन्या नरा नाम विभीषणसुराकपे तया ममेदमाख्यातम् मात्रा प्रहितया स्वयम् अविन्ध्यो नाम मेधावी विद्वान् राक्षसपुङ्गवः द्युतिमान् शीलवान् वृद्धः रावणस्य सुसम्मतः रामक्षयमनुप्राप्तम् रक्षसां प्रत्यचोदयत् न च तस्य च सुष्टात्मा शृणोति वचनं हितम् असंशयं भविश्रेष्ठ क्षिप्रं मां प्राप्स्यते पतिः अन्तरात्मा हि मे शुद्धः तस्मिंश्च बहवो गुणाः उत्साहं पौरुषं सत्यम् आशुषस्यं कृतज्ञता विक्रमश्च प्रभावश्च सन्धि वानरराघवे चल
चतुर्दशसहस्राणि राक्षसानां जघानयः जनस्थाने विना प्राणा शत्रुः कस्तस्य नो द्विजेत् न शक्यः स्वलयितुम् व्यसनैः पुरुषवृषभः अहं तस्य प्रभावज्ञा शक्रस्येव पुरोमजा शरजालांशुमान् शूरः कपे रामदिवाकरः शत्रुरक्षोमयम् तोयम् उपशोषम् नयिष्यति इति सञ्जल्पमानाम् रामार्थे शोककर्षिता अश्रुसम्पूर्णनयना उवाचवचनम् कपिः कृत्वैव दुवचो मह्यम् क्षिप्रमेष्यति राघवः शमोम् प्रकर्षयन्महे हर्ष्यक्षरसङ्कुलाम् अथवा मोदयिष्यामि त्वामध्येव वरानने अस्मादुपारोह मम भ्रष्टमनिन्द्रिते त्वाम् दुभृष्टगताम् कृत्वा सन्तरिष्यामि सागरम् शक्तिरस्ति हि मे वोढुम् लङ्कामपि सरावणाम् अहम् प्रसन्नमस्थाय राघवायाद्य मैथिली प्रावयिष्यामि शक्राय हव्यम् हुतमिमानदः दक्षस्य द्वैव वैदेहि राघवम् सह लक्ष्मणम् व्यवसाय समायुक्तम् विष्णुम् दैत्यवधेयता त्वद्दर्शनकृतोत्साहम् आश्रमस्तम् महाबलम् पुरन्दरनिवासीनम् नागराजस्य मूर्धनि पृष्ठमारोह मे देवे मालिकाङ्क्षस्वशोभने योगमन्विश्च रामेण शशाङ्केनैव रोहिणी कथयन्तीव चन्द्रेण सूर्येण च महार्चिषा मत्पृष्ठमभिरुह्य त्वम् ताराकाशे महार्णवो न हि मे सम्प्रयातस्य त्वामिदो नयतोऽङ्गने अनुगन्तुम् गतिम् शक्ताः सर्वे लङ्कानिवासिनः यथैवाहमिह प्राप्तः तथैवाहमसंशयः यास्यामि पश्य वैदेहि त्वामुद्यम्य विहायसम् मैथिली तु हरिश्रेष्ठा श्रुत्वा वचनमद्भुतम् हर्षविस्मित सर्वाङ्गे हनुमन्तमथा ब्रवीत् हनुमान् दूरमध्वानम् कथम् माम् वोढुमिच्छसि तदेव खलु ते मन्ये कपि त्वम् हरियोधपा कथम् वाल्पशरीरस्त्वम् मामितो नेतुमिच्छसि सकाशम् मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभा सीताया वचनम् श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान् नवम् परिभवम् कृतम् न मे जानाति सत्त्वम् वा प्रभावम् वासि देक्षणा तस्मात् पश्यतु वैदेहि यत्
द्रोहं मम कामतः इति सञ्चिन्त्य हनुमान् तदा प्लवगसत्तमः दर्शयामास वैदेह्याः स्वरूपमहिमर्दनः स तस्मात् पादमाद्देवान् आलोक्य प्रवरर्षभः ततो वर्धितुमारेभे सीता प्रत्ययकारणात् मेरुमन्दरसङ्काशः बभौ दीप्तानलप्रभः अग्रतो व्यवदस्थे च सीताया वानरोत्तमः हरिपर्वतसङ्काशः ताम्रवक्तो महाबलः वज्रदंशरणभो भीमः वैदेहीमिदमब्रवीत् स पर्वतवनो देशाम् साष्टप्राकारतोरणाम् लङ्कामिमां सनाथां वा नयितुं शक्तिरस्ति मे तदवस्थाप्यतां बुद्धिः अलं देवीकाक्षया विशोकं कुरु वैदेहि राघवं सह लक्ष्मणम् तं दृष्ट्वा भीमसङ्काशम् उवाच जनकात्मजा पद्मपत्रविशालाक्षे मारुतः सौरसंसुतम् तव सत्यं बलं चैव विजानामि महाकवे वायो इव गतिं चापि तेजश्चाग्नेरिवाद्भुतम् प्राकृतोऽन्यः कथं चैव भूमिमागन्तुमर्हति उदधेयं प्रमेयस्य पाणं वानरपुङ्गव जानामि गमने शक्तिं नयने चापि ते मम अवश्यं सम्प्रधायासु कार्यसिद्धिर्महात्मनः अयुक्तं तु कविश्रेष्ठ मम गन्तुं त्वया नख वायुवेगसवेगस्य वेगो मा मोहये त्वम् परिसागरौ प्रपतेयं हि ते पृष्टात् भयाद्वेगेन गच्छतः पतिता सागरे चाहं तिमिनक्रशाकुले भवेयमाशु विदशा यादसामन्नमुत्तमम् न चक्षे प्रयासार्थम् गन्तुं शत्रुविनाशन कळत्रवति सन्देहः त्वय्यस्याः संशयः ह्रियमाणां तु मां दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेयुराजिष्टा रावणेन दुरात्मना तैस्त्वं परिवृतः शूरैः शूलमुत्करपाणिभिः भवेस्त्वं संशयं प्राप्तः मया वीरकणत्रवान् सायुधातहो योनि राक्षसास्त्वं निरायुधः कथं शक्ष्यसि संयातुम् मां चैव परिरक्षितो युध्यमानस्य रक्षोभिः तव तैः क्रूरकर्मभिः प्रवचेयं हि ते पृष्टात् भयार्ता
सप्तमः अधरक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् साम्राये त्वाम् जयेयुः कपि सप्तमा अथवा युध्यमानस्य पतेयम् विमुखस्य ते पतितान् च गृहीत्वा न येयुः पापराक्षसाः माम् वाहयेत् विशसेयुधापि वा अव्यवस्थौ हि दृश्येते युद्धे जयपराजयौ अहम् वापि विपद्येयम् रक्षोभिरभिलज्जिता त्वत्प्रयत्नो हरिश्रेष्ठा भवेन्निष्फल एव तु कामम् त्वमसि पर्याप्तः निहन्तम् सर्वराक्षसान् राघवस्य यशो हीयेत् त्वया शस्तैस्तु राक्षसैः अथवा दाय रक्षांसि यजेयुः संवृते मा यत्र तेनाभिजानीयुः हरयो नापि राघवो आरम्भस्तु मदर्थोऽयम् ततस्तव निरर्थकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायत्तम् राघवस्य महात्मनः भ्रातॄणाम् च महाबाहो तव राजकुलस्य च तौ निराशो मदर्थन्तौ शोकसन्तापकर्षितौ सह सर्वहरिधर्भिः तक्षतम् प्राणसङ्ग्रहम् भर्तृभक्तिम् पुरस्कृत्य रामारण्यस्य वानरा न स्पृशामि शरीरम् तु पुंसो वानरपुङ्गव यदहङ्गायन संसर्शम् रावणस्य बलाद्गता अनीशानिम् करिष्यामि विनाथाविवशा सति यदि राहो दशग्रीवम् इह हत्वा सबान्धवम् मामितो गृह्य गच्छेत तस्य सदृशम् भवेत् श्रुता हि दृष्टाश्च मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देवगन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे समीक्षतम् संयति चित्रकार्मुकम् महाबलम् वासवसूर्यविक्रमम् स लक्ष्मणम् को विषहेत राघवम् हुताशनम् दीप्तमिवा निवेदितम् स लक्ष्मणम् राघवमादिमर्दनम् दिशागजम् मत्तमिव व्यवस्थितम् सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमम् शरार्चिषम् स मे हरिश्रेष्ठ स लक्ष्मणम् पतिम् स योधमम् क्षिप्रमिहोपपादया चिराय रामम् प्रतिशोकर्षिता कुरुश्रमाम् वानरमुख्यहर्षिता इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तत्रिंशः सर्गः अथ श्रीमद् रामायणे आ
आदिकाव्ये सुंदरकांडे अष्टात्रिंशः सर्गः ततस्स कपिशार्दूलः तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः युक्तरूपं त्वया देवि भाषितं शुभदर्शने सदृशं श्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीत्वं न तु समर्थं हि सागरं व्यतिवर्तितुं मामधिष्ठाय विस्तीर्णं शतयोजनमायतम् द्वितीयं कारणं यच्च प्रवेशविनयान्विते रामाधन्यस्य नार्हामि संस्पर्शमिति जानके एतत्ते देवि सदृशं पद्यास्तस्य महात्मनः काव्यं ज्ञात्वामृते देवि ब्रूयाद्दशनमीदृशम् श्रोष्यते देव कापुत्सः सर्वं निरवशेषतः चेष्टितं यत्त्वया देवि भाषितं मम जाग्रतः कारणैर्बहुभिर्देवि रामप्रियचिकीर्षया स्नेहप्रसन्न मनसा मयैतत्समुदीरितम् लङ्काया दुष्प्रवेशत्वात् दुस्तरत्वान् महोदधेः सामर्थ्यादात्मनश्चैव मयैतत्समुदीरितम् इच्छामि त्वा समानेतुम् अद्यैव रघुबन्धुना गुरुस्नेहेन भग्या च नान्यतैतदुदाहृतम् यदि लोत्सहसे यातुम् मया सार्धमनिन्दिते अभिज्ञानं प्रयच्छ त्वं जानीयात् राघवो हि तत् एवमुक्त्वा हनुमता सीतासुरसुतो मम उवाच वचनं मन्दम् बाष्पप्रग्रथिताक्षरम् इदं श्रेष्ठमभिज्ञानम् ब्रूयास्त्वं तु मम प्रियम् शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः प्राच्यमूलफलोदके तस्मिन् सिद्धाश्रमे देशे मन्दारिण्याभ्यदूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्ना तवाङ्गे समुपाविशम् ततो मांससमायुक्तः वायसपर्यतुण्डयत् तमहं लोष्ट्रमुद्यम्य वारयामिस्ममायसम् धारयन् स च मां काकः तत्रैव परिलीयते न चाप्युपानमन्मांसात् भक्षार्थी बलिभोजनः उत्कर्षसंवाच्यरशनाम् क्रुद्धायां मयि पक्षिणी स्रस्यमाने च वसने ततो दृष्ट्वा त्वयाव्यहम् त्वया महसिता चाहम् क्रुद्धा संलज्जिता तदा भक्षक्रुद्धेन काकेन दारिता त्वामुपागता आसीनस्य च ते शान्ता पुनरुत्सङ्गमाविशम् क्रुध्यन्ती च प्रहृष्टेन त्वयाहं परिसान्त्विता बाष्पपूर्णमुखी मन्दम् चक्षुषी परिमार्जते लक्षिताहं त्वया नाथ
विश्रमा प्रसुप्ता च राघवाङ्केभ्यहम् चिरम् पर्यायेण प्रसुप्तश्च ममाङ्के फलदाग्रजः स तत्र पुनरेवाथ वायसः समुपागमत् ततः सुप्त प्रबुद्धा माम् रामस्याङ्कात् समुद्भिदाम् वायसः सहसा गम्य विदधारस्तनान्तरे पुनः पुनरथोत्पत्या विदधारसमाभृशम् ततः समुक्षितो रामः मुक्तैशोणितबिन्दुभिः वायसेन ततस्तेन बलवत्कृष्यमानया समया बोधितः श्रीमान् सुखसुप्तः परन्तपः समान् दृष्ट्वा महाबाहुः मिथुनां स्तनयोस्तदा आशीर्विषयः क्रुद्धः श्वसन् वाक्यमभाषत केन तेनागनासोरु वीक्षतम् वै स्तनान्तरम् कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तम् वै वायसम् समुदैक्षत नखैः सरुधिरैस्तीक्ष्णैः मामेवाभिमुखम् स्थितम् पुत्रः किल स शस्त्रस्य वायसः पतताम् वरः धरान्तरगतः शीघ्रम् पवनस्य गतौ समः ततस्तस्मिन् महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरम् मतिम् मतिमताम् वरः सदर्भम् संस्तराद्दृश्य ब्राह्मेणास्त्रेण योजयत् सदीप्त इव कालाग्निः ज्वलाभिमुखो द्विजम् सतम् प्रदीप्तम् चिक्षेप दर्भम् तम् वायसम् प्रति ततस्तम् वायसम् दर्भः सोमवरे रुजगामः अनुसृप्तस्तदा काकः जगाम विविधाम् गतिम् लोककाम इमम् लोकम् सर्वम् वै विचचारः सपित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीलोकान् सम्परिक्रम्य तमेव शरणम् गतः सतम् निवदितम् भूमौ शरण्यः शरणागतम् वधारहमपि काकुत्स्थः कृपया पर्यपालयत् न शर्म लब्ध्वा लोकेषु तमेव शरणम् गतः परिद्यूनम् विषण्णम् च सतमायान्तमब्रवीत् मोघम् कर्तुम् न शक्यन्तो ब्राह्ममस्त्रम् तदक्ष्यताम् हिनस्तु दक्षिणाक्षिप्तत् शर इत्यथ सोऽब्रवीत् ततस्तस्याक्षिकाकस्य हिरस्तस्म सदक्षिणम् दत्त्वा सदक्षिणम् नेत्रम् प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टेन वीरेण प्रतिभेदे स्वमालयम् मत्कृते काकमात्रे तु ब्रह्मास्त्रम् समुदीरितम् कस्माद्यो माम् हरत्वत्तः क्षमसेतम् महीपते सकुरुष्व महोत्साहः कृपाम् मयि ददर्शभा त्वया नाथवती नाथ ह्यनाथा इव
दृश्यते आंग्रजस्यं परो धर्मः तत्त एव मया श्रुतः जानामि त्वं महावीर्यं महोत्साहं महाबलम् अपारपारमक्षोभ्यं गाभीर्यात् सागरोपणं भक्तारं ससमुद्राय धरण्यावासमोपमम् एवमस्त्रमिदां श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रं रक्षस्सु मयोदयति राघवः न नागानापि गन्धर्वाः नासुरा न मरुद्गणाः रामस्य समरे वेगम् शक्ता प्रति समाधितुम् तस्य वीर्यवतः कश्चित् यद्यस्ति मयि सम्भ्रमः किमर्थं न शरैः शेक्ष्णैः क्षयं नयति राक्षसा भ्रातुरादेशमालाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न मां वीरः परित्राति महाबलः यदि तौ पुरुषौ व्याघ्रौ वायुरग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चित् महदस्ति न संशयः समर्थावपि तौ यन्मां नावेक्षेते परन्तपौ वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम् अथा प्रवीण महातेजः हनुमान् मारुतात्मजः त्वच्छोकविमुखो रामः देवि सत्येन मे शपे रामे दुःखाभिमन्ये च लक्ष्मणः परितप्यते कथञ्चित् भवती दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तमनिन्दिते तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवम् राघवस्त्वां विशालाक्षे नेष्यति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाच्यः लक्ष्मणश्च महाबलः सुग्रीवोपापि तेजस्वी हरयोऽपि समागताः इत्युक्तवति सस्मिंश्च सीतासुरसुतोपमा उवाचशोकसन्तप्ता हनुमन्तं प्लवङ्गमम् कौसल्यालोकभर्तारम् सुषुवेयं मनस्विनी तं ममार्थे सुखं पृच्छ शिरसा चाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यं च विशालाय पृथिव्यामपि दुर्लभम् पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामं सुमित्रायेण सुप्रजाः आनुकूल्येन धर्मात्मा यत्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन् वने सिंहस्कन्धो महाबाहुः मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मां समाचरन् क्रियमाणां तदा वीरः
तु माम वेद लक्ष्मणः वृद्धो वसेवे लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रः प्रियश्रेष्ठः सदृशश्वसुरस्य मे मम प्रियतरो नित्यम् भ्राता रामस्य लक्ष्मणः नियुक्तो धुर्यस्यान्तो तामुद्वहति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरे सममार्थाय कुशलम् वक्तव्यो वचनान् मम मृदुर्नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठा दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणम् हरिसत्तम राघवस्त्वम् समारम्भात् मयि यत्नपरो भवेत् इदम् ब्रूयाश्च मे नाथम् शूरम् रामम् पुनः पुनः जीवितम् धारयिष्यामि मासम् दशरथात्मजा ऊर्ध्वम् मासान्न जीवेयम् सत्येनाहम् ब्रवीमि ते ततो वस्त्रगतम् उक्त्वा दिव्यम् चूडामणिम् शुभम् प्रयेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरः मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास न ह्यस्य प्राभवद्भुजः मणिरत्नम् कविवरः प्रतिगृह्याभिवाद्य च सीताम् प्रदक्षिणम् कृत्वा प्रणतः पार्श्वतस्थितः हर्षेण महता युक्तः सीता दर्शनजेन सह हृदयेन गतो रामम् शरीरेण तु विष्ठितः मणिवरमुपगृह्य तम् महार्हम् जनकरूपात्मजया धृतम् प्रभावान् गिरिरिव पवनावधूतमुक्तः सुखिलमना प्रतिसङ्क्रमम् प्रपेदे इत्याशे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टात्रिंशत् सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे एकोनचत्वारिंशत् सर्गः मणिं दत्त्वा ततः सीता हनुमन्तमथा ब्रवीत् अभिज्ञानमभिज्ञातम् एतद्रामस्य तत्त्वतः मणिं तु दृष्ट्वा रामो वै त्रयाणाम् संस्मरिष्यति वीरो जनन्या मम च राज्ञो दशरथस्य च सभूयस्त्वम् समुत्साहे चोदितो हरिसत्तमा अस्मिन् कार्यसमारम्भे प्रचिन्तय यदुत्तरम् त्वमस्मिन् कार्यनिर्योगे प्रमाणम् हरिसत्तम हनुमान् यत्नमास्थाय दुःखक्षयकरो भव तस्य चिन्तयतो यत्र दुःखक्षयकरो भवेत् सतथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसावन्द्य वैदेही गमनायोपचक्रमे ज्ञा
ज्ञात्वा संप्रस्थितं देवि वानरं मारुतात्मजं बाष्पगद्गदया वाचा मैथिली वाक्यमब्रवीत् कुशलं हनुमान् भूयः सहितौ रामलक्ष्मणौ सुग्रीवञ्च सहाक्यम् वृद्धान् सर्वांश्च वानरान् ब्रूयास्त्वं वानरश्रेष्ठ कुशलं धर्मसंहितं यथा स च महाबाहुः मां तारयति राघवः अस्मात् दुःखामुषु संरोधात् त्वं समाधातुमर्हसि जीवन्ति मां यथा रामः सम्भावयति कीर्तिमान् तथा हनुमान् वाच्यं वाचा धर्ममवाप्नुहि नित्यमुत्साहयुक्ताश्च वाचश्रुत्वा त्वयेताः वर्धयिष्ये दाशरथेः पौरुषं मदवास्तये मत्सन्देशयुता वाचः त्वत्तः श्रुत्वैव राघवः पराक्रमविधिं वीरः विधिवत् संविधास्यति सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरतो वर्गेत् क्षिप्रमेष्यति कातुत्सः हर्यक्षप्रवरेश्वरः यस्ते युधि विजिज्ञाने शोकं व्यपनयिष्यति न हि पश्यामि मर्त्येषु नासुरेषु सुरेषु वा यस्तस्य क्षिपतो बाणान् स्थातुमुत्सहते ग्रतः अप्यर्कमपि पर्जन्यम् अपि वैवस्वतं यमम् न हि सोढुं रणे शक्तः तव हेतोर्विशेषतः स हि सागरपर्यन्ताम् महीं शासितुमीहते त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं जानकी बहु मेनेथ वचनं चेदमब्रवीत् ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं सौहार्दादनुमानयते यदि वा मन्यसे वीरा वसैकाहमरिन्दमा कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चेदल्पभाग्याय सान्निध्यात् तव वानर अस्य शोकस्य महतः मुहूर्तं मोक्षणं भवेत् गते हि हरिशार्दूल पुनरागमनाय तु प्राणानामपि सन्देहः मम स्यान्नात्र संशयः प्रवादर्शनयोशोनः भूयो मां परितापयेत् दुःखादुःखपरामृष्टा दीपयन्निव वानरा अयं च वीरसन्देहः तिष्ठतीव ममाग्रतः सुमहां स्वसहायेषु हर्यक्षेषु हरीश्वरा कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्यक्षसैन्यानि तौ वानरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्तिस्याद्वैनतेजस्य
tava vamarutasya va tadasmin karya niryoge virayivam duratikrame kim pashyasi samadhanam tvam hi karyamidam varaha kamamasya tvamevaikaha karyasya parisadhane paryapta palavirakhna yashasyaste phalodayaha balai samagrair yadima ravanam jitya sanyuge vijaye swapurim yayat tattu nesyat yashaskaram shaistu sankulam krutva lankam parapalardhanah मान्नयेद्यधिकागुस्तः तस्य संशोषं भवेत् तस्य धातस्य विक्रांतं अनुरूपं महात्मनः भवेदाहव शूरस्य तथा त्वमुपमादया तदर्थोपहितं वाक्यं सहितं हेतु संहितम् निशम्य हनुमान् शेषम् वाक्यमुत्तरमब्रवीत् देवि हर्यक्षसैन्यानाम् ईश्वरः प्लवतां वरः सुग्रीवः सत्त्वसम्पन्नः तवार्थे कृतनिश्चयः स वानरसहस्राणाम् कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेहि राक्षसानां निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनः सङ्कल्पसम्पादाः निदेशे हरयस्थिताः येषां लोकनिनाथस्तात् नैर्यक्सज्जते गतिः न च कर्मसु सीदन्ते महत्स्वमित तेजसः असकृतैर्महोत्साहैः ससागरधराधरा प्रदक्षिणीकृता भूमिः वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चित् नास्ति सुग्रीवसन्निधौ अहम् तावदिह प्राप्तः किम् पुनस्ते महाबलः न हि प्रविष्टा प्रेष्यन्ते हेतरे जनाः तदलम् परितापेन देवि शोको व्यपैकुले येनोत्पातेन ते लङ्काम् येष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विमोदितौ त्वत्सकाशम् महासत्रौ नृसिंहावागमिष्यतः तौ हि वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीम् लङ्काम् सायकैर्विधमिष्यतः सगणम् रावणम् हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे स्वपुरम् प्रति यास्यति तदाश्वसि हि भद्रम् ते भवत्वम् कालकाङ्क्षिणी न चिराद्रक्ष्यसे रामम् प्रज्वलन्तमिवानलम् निहते राक्षसेन्द्रेऽस्मिन् सपुत्रामात्यबान्धवे त्वम् समेष्यसि रामेण शशाङ्केनेव रोहिणी क्षिप्रम् त्वम् देवि शोकस्य पारयास्यसि मैथिली रावणम् चैव रामेण निहतम् द्रक्ष्यसे चिरात् एवमाश्वास्य वैदेहि
मतिं कृत्वा वैदेहीं पुनः प्रवीत तमरिदं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं नखदंष्ट्रायुधान्वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्तताङ्कपि मुख्यानाम् आर्ये यूथान्यनेकशः सतु मर्माणि घोरेण ताडितो मन्मथेषुणा न शर्म लभते रामः सिंहार्दित इव द्विपः मारुतो देवि शोकेन मा भूत्ते मनसो प्रियम् शचीव पत्या शक्रेण भर्त्रा माधवदेह्यसि रामाद्विशिष्टः कोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ नास्मिं क्षणं वत्स्यसि देवि देशे रक्षो गणैरध्युषिते रौद्रे न ते चिरादागमनं प्रियस्य क्षमस्वत्सङ्गमकालमात्रम् इत्याशे श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे एकोनचत्वारिंशः सर्गः अथ श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे चत्वारिंशः सर्गः श्रुत्वा तु वचनं तस्य वायुसूरोर्महात्मनः उवाचात्महितं वाक्यं सीतासुरसुतोपमा त्वां दृष्ट्वा प्रियभट्टारं संप्रहृष्यामि वानर अर्धसञ्जातसस्येव वृष्टिं प्राप्य वसुन्धरा यथा तं पुरुषं व्याघ्रं गात्रैः शोकाभिकर्षितैः संसृशेयं सकामाहं तथा कुरुदयां मयि अभिज्ञानं च रामस्य दद्या हरिगणोत्तमा क्षिप्तामिषीतां काकस्य कोपादेकाक्षिशालिनी मनःशिलायास्तिलकः गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तङ्गिलस्मर्तुमर्हसि सवीर्यवान् कथं सीतां हृतां समनुमन्यसे वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमः एष चूडामणिर्दिव्यः मया सुपरिरक्षितः एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिव नखा एष निर्यातितः श्रीमान् मया देवारिसम्भवः अतः परं न शक्ष्यामि जीवितं शोकलालसा असह्यानि च दुःखानि वाचश्च हृदयच्छिदः राक्षसीनां सुघोराणां प्रकृते मनसयाम्यहम् धारयिष्यामि मासन्दो जीवितं शत्रुसूदना मासादोर्ध्वन्न जीविष्ये त्वया हीना नृपात्मजा घोरो राक्षसराजोऽयं दृष्टिश्च न सुखामयी त्वाञ्च श्रुत्वा विसज्जन्तं
नजीवेजमहं क्षणं वैदेह्या वचनं श्रुत्वा करुणं साश्रुभाषितं तथा ब्रवीन् महातेजः हनुमान् मारुतात्मजः त्वच्छोक विमुखो रामः देवि सत्येन ते शिपे रामे दुःखाभिभूते तु लक्ष्मणः परिलप्यते कथञ्चित् भवति दृष्टा न कालः परिशोचितम् इमं मुहूर्तं दुःखानाम् अन्तं द्रक्ष्यसि भामिनी तावुभौ पुरुषौ व्याघ्रौ राजपुत्रावरिन्दमौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा तु समये क्रूरम् रावणं सह बान्धवम् राघवो त्वां विशालाक्षे स्वाम्बुरीं प्रापयिष्यतः यत्तु रामो विजानीयात् अभिज्ञानमनिन्द्यते प्रीतिसञ्जननं तस्य भूयस्थं दातुमर्हसि साब्रवीत्तमेवेति मया विज्ञानमुत्तमम् एतदेव हि रामस्य दृष्ट्वा मत्केशभूषणम् श्रद्धेयम् हनुमानायम् तव वीर भविष्यति सतम् मणिनरम् गृह्य श्रीमान् प्लवरसत्तमः प्रणम्य शिरसा देवीम् गमनायोपचक्रमे तमुत्पादकृतोत्साहम् अवेक्ष्य हरिमङ्गलम् वर्धमानम् महावेगम् उवाच जनकात्मजा अश्वपूर्णमुखेन बाष्पगदया गिरा हनुमान् सिंहसङ्काशो भ्रातरो रामलक्ष्मणो सुग्रीवं च सहात्यम् सर्वान् ब्रूयाख्यमामयम् यथा दशमहाबाहुः माम् तारयति राघवः अस्मार्दुःखाम्बुसंरोधात् त्वम् समाधातुमर्हसि इमम् च तीव्रम् मम शोकवेगम् रक्षोभिरेभिः परिभत्सनम् च ब्रूयास्तु रामस्य गतः समीपम् शिवश्च ते भासु हरिप्रवीर स राजपुत्र्या प्रतिवेदितार्थः कविकृतार्थः परिहृष्टदेताः अल्पावशेषम् प्रसमीक्ष्य कार्यम् दिशम् योगीचीम् मनसा जनाम इत्याशे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे चत्वारिंशः सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे एकचत्वारिंशः सर्गः स च वाग्भिः प्रशस्ताभिः गमिष्यन् भूरिहस्तया तस्मादेशाद् वक्रम्य चिन्तयामास वानरः अल्पशेषमिदम् कार्यम् दृष्टे रमशेषा त्रीरुपायादिक्रम्य चतुर्थय्य दृश्यते न सामरक्षसुगुणाय कल्पते न दानमर्थोपचिते सुयुज्यते न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीराहिरणे हि राक्षसाः कथञ्चिदीयुर्यदिहाद्यमार्दवम् कार्ये कर्म निर्दिष्टे यो बहोल्यपि साधये पूर्वकार्याविरोधेन सकार्यम् कर्तुम्
अर्हति न ह्येकः साधको हेतुः स्वल्पस्यापि ह कर्मणः यो ह्यर्थं बहुधा वेद ससमर्थोऽर्थ साधने इहैव तावत् कृत निश्चयो ह्यहम् यदि व्रजेयं प्लवगेश्वरालयम् परात्मसम्मर्दविशेषतत्त्ववित् कदर्तृतं स्याम् मम कथं नु खल्वत्य भवेत् सुभागतम् प्रसह्य युद्धम् मम राक्षसैः सह तथैव खल्वात्मबलम् च सारवत् सम्मानयेन्माम् चरणे दशाननः ततः समासाद्यरणे दशाननम् समन्त्रिवर्गम् सबलप्रदायिनम् हृदि स्थितम् तस्य बलम् बलम् च सुखेन भक्त्वाहमिदः पुनर्व्रजे इदमस्य प्रशंसस्य नन्दनोपममुत्तमम् वनम् नेत्रमनक्कान्तम् नानाद्रुमलतायुतम् इदम् विध्वंसयिष्यामि शुष्कम् वनमिवानलः अस्मिन् भग्ने ततः कोपम् करिष्यति दशाननः ततो महत्साश्वमहारथद्विपम् बलम् समादेक्ष्यति राक्षसाधिपः त्रिशूलकालाय सपट्टसायुधम् ततो महद्युद्धमिदम् भविष्यति अहम् तु तैः संयति चण्डविक्रमैः समेत्य रक्षोभिरहस्य विक्रमः निहत्य तद्रावणचोदितम् बलम् सुखम् गमिष्यामि कपीश्वरालयम् ततो मारुतवत्क्रुद्धः मारुतिर्भीमविक्रमः ऊरुवेगेन महता द्रुमान् क्षेत्रुमथारभते ततस्तु हनुमान् वीरः बभञ्जप्रमदावनम् मत्तद्विजसमाघुष्पम् नानाद्रुमलतायुतम् तद्गणम् मथितैर्वृक्षैः भिन्नैश्च सनिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूवा प्रियदर्शनम् नानाशकुन्तविरुतैः प्रभिन्नैः सनिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतम् नभौ तद्वनम् तत्र दावानलहतम् यथा व्याकुलावरणारेजुः विह्वला इव लालताः लतागृहैश्चित्रगृहैश्च नाशितैः महोरगैर्व्यालमृगैश्च निर्धुतैः शिरागृहैरुन्मथिधैस्तथा गृहैः प्रणक्षरूपम् सा विह्वला शोकलता प्रधाना वनस्थले शोकलता प्रधाना जाता दशास्य प्रमदा वनस्य कपेर्बलाद्धि प्रमदा वनस्य नदस्य कृत्वार्थपदेर्महाकभिः महद्व्यलीकम् मनसो महात्मनः युयुत्सुरे को बहुभिर्महाबलैः श्रियाज्वलम् स्तोरणमास्थितकविः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे एकचत्वारिंशः सर्गः वृक्षभङ्गस्वनेन च बभूवस्त्रासम्भ्रान्ताः सर्वे रङ्गानि वासिनः विद्रुवाश्च भयस्तस्ता विनेतुर्मृगपक्षिणः रक्षसाञ्च निमित्तानि क्रूराणि प्रतिपेदिने
ततो गतायाम् निद्रायाम् राक्षस्यो विकृतानाः तद्वनन्दृशुर्भग्नम् तम् च वीरम् महाकपिम् सदा दृष्ट्वा महाबाहुः महासस्तो महाबलः चकारसु महद्रूपम् राक्षसीनाम् भयावहम् ततस्तङ्गिरिसङ्काशम् अधिकायम् महाबलम् राक्षस्यो वानरम् दृष्ट्वा पप्रच्छर्जनकात्मजम् कोऽयम् कस्य कुतो वायम् किम् निमित्तमिहागतः कथम् त्वया सहानेन संवादः कृत इत्युत आचक्ष्वयो विशालाक्षी मा भूते सुभगे भयम् संवादमसिताभाङ्गे त्वया किम् कृतवानयम् अथा प्रवेतदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसाम् भीमरूपाणाम् विज्ञाने मम का गतिः यूयमेवाभिजानीत योयम् यद्वा करिष्यति अहिरेव ह्यहे पादान् विजानाति न संशयः अहमप्यस्य भीतास्मि नैनम् जानामि तोऽन्वयम् वेत्मि राक्षसमेवैनम् कामरूपिणमागतम् वैदेह्यावचनम् श्रुत्वा राक्षस्यो विद्रुहांशः स्थिता काश्चित् गता काश्चित् रावणाय निवेदितुम् रावणस्य समीपे तु राक्षस्यो विकृतानाः विरूपम् वानरम् भीमम् आख्यातुमुपचक्रमुः अशोकवनिकामध्ये राजन् भीमवपुः कविः सीतया कृतसंवादः तिष्ठत्यमिदविक्रमः न च तम् जानकी सीता हरिम् हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति वासवस्य भवेत् दूतः दूतो वै श्रवणस्य वा प्रेषितो वा विरामेण सीताम् भेषणकाङ्क्षया तेन त्वद्भुतरूपेण यत्र तव मनोहरम् नानामृगणाकीर्णम् प्रमृष्टम् प्रमदानम् न तदुद्देशः यस्ते न विनाशितः यत्र सा जानकी सीता स ते न विनाशितः जानकी रक्षणार्थम् वा श्रमाद्वा नोपलभ्यते अथवा श्रमस्तस्य सैव तेनाभिरक्षिता चारुपल्लवपुष्पाढ्यम् यम् सीता स्वयमास्थिता प्रवृद्धः शिशुपावृक्षः सेनाभिरक्षितः तस्योऽग्रदूपस्योऽग्रत्वम् दण्डमाज्ञातुमर्हसि सीता सम्भाषितायेन तत्त्वम् च विनाशितम् मनः परिगृहीताम् ताम् तव रक्षो गणेश्वर कस्सीतामपि भाषेत यो न स्यात्यक्तजीवितः राक्षसीनाम् वद श्रुत्वा रावणो राक्षसेश्वरः सुतार्निरिवज्वाला कोपसंवर्तिते क्षणः तस्य गृहस्य नेत्राभ्याम् प्रापतन्नाश्रबिन्दवः दीप्ताभ्यामिरदीपाभ्याम् सार्चिनस्नेहबिन्दवः आत्मनसदृशान् शूरान् किङ्करान् नाम राक्षसान् व्याधिदेशमातेज निग्रहार्थम् हनूमतः तेषामशीति साहस्रम् किङ्कराणाम् तरस्विनाम् निर्ययुर्भवना तस्मात् कूटमुग्रपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभ्यारथः सर्वे हनुमग्रहणोन्मुखाः तेजकीर्णम् समासाद्य तोरणस्य
अभिवेदुर् महावेगाः पतङ्गा इव पावकम् एकलाभिर्विचित्राभिः परिघैः काञ्चनाङ्गलैः आजग्रर्वाणरश्रेष्ठम् शरैश्चादित्यसन्निभैः मुद्गरैः पट्टिशैः शूलैः प्रासोमरशक्तिभिः परिवार्य हनुमन्तम् सहसा वस्तुरक्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः चिरावाविध्यमाङ्गूलम् नहादजमहास्वरम् सभूत्वा सुमहाकायः हनुमान् मारुतात्मजः दृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महाभ्रासान्नादिना भेदुर्विहङ्गा गगनात् उच्चैश्चेदमघोषयत् जयत्यतिफलो रामः लक्ष्मणश्चमहाबलः राजा जयति सुग्रीवः राघवेणाभिपालितः दासोऽहङ्गोऽसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानाम् विहङ्गा मारुतात्मजः नरावरसहस्रे युद्धे प्रतिबलम् भवेत् शिलाभिस्तु प्रहरतः पावैश्च सहस्रशः अर्थयित्वा पुरीम् लङ्काम् अभिवाद्य जनैः समृद्धार्थो करिष्यामि मिशताम् सर्वरक्षताम् तस्य सन्नादशब्देन ते भवन्भयशङ्गिनाः ददृशुश्च हनुमन्तम् सन्ध्यामेकमिवोणदम् स्वामि सन्देश निःशङ्काः तरस्ते राक्षसा कविम् चित्रैः प्रहरणैर्भीमैः अभिवेदुस्ततुस्तदः सतैः परिवृतशूरैः सर्वदर्शमहाबलः आसदाय सम्भीमम् परिघम् तोरणाश्रितम् सतम् परिघमादाय जघानलजलीजलान् समन्नगमिलादाय स्फुरन्तम् विलसावसः विचचाराम्बरे वीरः परिगृह्य समारुतिः सूदयामास वज्रेण दैत्यानिव सहस्रवृत् सहर्ता राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरः तोरणम् समुपाश्रितः ततस्तस्मात् भयान्मुक्ताः कलिचित्रत्वराक्षसाः निहताम् किङ्कराम् सर्वान् रावणाय न्यवेदयन् सराक्षसानाम् निहतम् महत्फलम् निशम्य राजा परिवृत्तलोचनः समादेशाप्रतिनम् पराक्रमे प्रहस्तपुत्रम् समदेशोजयम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे द्विचत्वारिंशः सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे द्विचत्वारिंशः सर्गः ततः स किङ्करान् हत्वा हनुमान् स्थानमास्थितः वनम् भग्नम् मया चैत्य प्रासादो न विनाशितः तस्मात् प्रासादमप्येवम् भीमम् मिथ्यम् सयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलम् चैत्य प्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरोह हरिश्रेष्ठः हनुमान् मारुतात्मजः आरुह्य गिरिसङ्काशम् प्रासादम् हरियूथपः बहु समेजाः प्रतिसूर्य विबोधितः सम्प्रदृश्य चतुर्धर्षम् चैत्यप्रासादमुत्तमम्
हनुमान् प्रज्वलन् लक्ष्म्या पारियाप्तोपमोऽभवत् सहोत्वा सुमहाकायः प्रभवान् मारुतात्मजः धृष्टमा स्फोटयामास लङ्कां शब्देन भूरिन् तस्य स्फोटितशब्देन महाराष्ट्रोत्रघातिनां पेतुर्विहङ्गमास्तत्र चैत्यपादाश्रमोहिताः अस्त्रविद्ययतां रामः लक्ष्मणश्च महाबलः राजा यजसि सुग्रीवः राघवेनाभिपालितः दासोऽहं गोसलेन्द्रस्य रामस्याघ्निष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिराभिस्तु प्रहरतः पालवैश्च सहस्रः अर्थयित्वा उरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसाम् एवमुक्त्वा चैत्यस्थान् हरियूथपः नाथीमनिर्हारः रक्षसां जनयन् भयम् तेन शब्देन महता चैत्यपालाश्रतयुः गृहीत्वा विविधास्त्रान् प्रासान् खड्गान् परश्वथान् विसृजन्तो महाकाय मारुतिं पर्यवायन् एकदाभिर्विचित्राभिः परिहैः काञ्चनाङ्गदैः आदिगर्वानरश्रेष्ठम् बाणैश्चादित्यसन्निभैः आवर्तैव गङ्गायाः तोयस्य विपुलो महान् परिक्षिप्य हरिश्रेष्ठम् सबहोरक्षसाङ्गणः ततो भावात्मनःकृतः भीमरूपम् समास्थितः प्रासादस्य महान्तस्य स्तम्भम् हेमपरिश्रुतम् उत्पाटयित्वा वेगेन हनुमान् पावनात्मजः ततस्तम्भ्रामयामास शतधारम् महाबलः तत्र जाग्निर्समभवत् प्रासादश्चाप्यलह्यता दह्यमानन्दलोषा प्रासादम् हर्योतमः सराक्षसशतम् हत्वा वज्रेणेन्द्रविलासराय अन्तरिक्षे स्थितः श्रीमान् इदम् वचनमब्रवीत् मारुषाणाम् सहस्राणि विसृष्टानि महात्मनाम् वलिनाम् वानरेन्द्राणाम् सुग्रीवशवर्तिनाम् अटन्ति वसुधान् कृत्स्नाम् वयमन्येषाः दशनागबलाः केचित् केचित् दशगुणोत्तराः केचिन्नागसहस्रस्य बहूस्तुल्यविक्रमाः सन्ति सौखबलाः केचित् केचित् वायुबलोपमाः अप्रमेयबलाश्चान्ये तत्रा संहरियोथपाः ईदृग्विधैस्तु हरिभिः मृगोरन्तर्कालिभिः शतैः शतसहस्रैश्च कोटिभिरयुतैरपि आगमिष्यति सुग्रीवः सर्वेषाम् वो निशूदनः नेयमस्ति पुरी लङ्का न यूयम् न च रावणः यस्मादिक्ष्वाकुनाधया बद्धम् वैरम् महात्मना इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे त्रिचत्वारिंशत् सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे चतुश्चत्वारिंशत् सर्गः सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतोपरी जम्बुमाली महादंष्ट्रः निर्जगामसमर्थः रक्तमाल्य
रुचिरकुण्डलः महान् विवृत्तनयनः चण्डः समरदुर्जयः धनुश्चक्रधनुः प्रख्यम् महद्रुचिरसायकम् विस्फारयानो वेगेन वज्राशनिसमनुस्मनम् तस्य विस्फारघोषेण धनुषो महराजः रदिशश्च नभश्चैव सहसा समपूर्यः रथे मखरयुक्तेन तमागतमुदीक्ष्य सः हनुमान् वेगसम्पन्नः जहर्षचलना च तन्तोरणविलङ्कस्थम् हनुमन्तम् महाकविम् जम्बुमाली महाबाहो दिव्याधनिशैः शनैः अर्थचन्द्रेण वदने शिरस्येकेन करणिना बाहो दिव्याधनालाचैः दशविश्वम् कपीश्वरम् तस्य तच्छुशुभे ताम्रम् शरेणाभिहतम् मुखम् शरदीवाम्बुजम् फुल्लम् विरिद्धम् भास्कररश्मिना तत्तस्य रक्तम् रक्तेन रञ्जितम् शुशुभे मुखम् यथाकाशे महापद्मम् सिक्तम् चन्दनबिन्दुभिः चुकोपबाणाभिहतः राक्षसस्य महाकविः ततः पार्श्वे त्रिपुलाम् ददर्श महतीम् शिलाम् तरसाताम् समुत्पाट्य चिक्षेप बलवद्बली ताम् शरैर्दशभिः क्रुद्धः ताडयामास राक्षसः विपन्नम् कर्म तद्दृष्ट्वा हनुमाश्चण्डविक्रमः सारम् विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तम् कविम् दृष्ट्वा सालवृक्षम् महाबलम् चिक्षेप सुबहून् बाणान् जम्बुमाली महाबलः सारम् चतुर्भिश्चिच्छेद पारम् पञ्चभिर्भुजे तरस्येकेन बाणेन दशभिस्तु स्थानान्तरे सशरैः पूरिततनुः क्रोधेन महतावृतः तमेव वैहम् गृह्य भ्रामयामास वेगतः अतिवेगोतिवेगेन भ्रामयित्वा बलोत्कटः परिहम् पातयामास जम्बुमालेर्महोरसि तस्य चैव शिरो नास्ति न बाहो न जानुनि न धनुर्नरसो नाश्वाः तत्रा दृश्यन्तमेषवः सहवस्तरसातेन जम्बुमाली महाबलः पपातनिहो भूमौ चूर्णिताङ्गविभूषणः जम्बुमाली चरणम् किङ्कराश्च महाबलान् शुक्रोधरावण श्रुत्वा कोपसंरक्तलोचनः सर्वोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रालीर्य विक्रमान् समादिदेशाशु दिशाचरेश्वरः इत्याशे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे चतुश्चत्वारिंशत् सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चचत्वारिंशत् सर्गः ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणः सुताः निर्ययुर्भवनात् तस्मात् सप्त सप्ताचिरक्षसः महाबलपरिवाराः धनुष्मन्तो महाबलाः कृतास्तास्त्रविदाम् श्रेष्ठाः परस्परदेशिनः हेमजालपरिक्षिप्तैः ध्वजवद्भिः पताङ्गिभिः ओयदस्वननिर्घोषैः
वाजियुक्तैर् महारथैः तप्तकाञ्चन चित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टाः तडित्वन्तैवाम्बुदाः जनन्यस्तु ततस्तेषाम् विदित्वा किङ्करान् हतान् बभूवः शोकसम्भ्रान्ताः सबान्धवसुहृज्जनाः ये परस्परसङ्घर्षात् सप्तकाञ्चनभूषणाः अभिवेतुर्हनूमन्तम् तोरणस्थमस्थितम् सृजन्तो बाणवृष्टिन्ते रथगर्जितविश्वनाः वृष्टिमन्त इमाम् भोधाः विजेरुर्मीरुताम्बुदाः अवकीर्णस्ततस्ताभिः हनूमान् शरवृष्टिभिः अभवत्संमृताकारः शैलराणिलवृष्टिभिः सशान्मोघयामास तेषामाशु च कविः रथवेगम् च लीलाम् विचरन् विमले परे सते क्रीडम् धनुष्मद्भिः योऽग्निरीरः प्रकाशते धनुष्पद्भिर्यथा मेघैः मारुतः प्रभुरम्बरे सकृत्वा निरलम्भोरम् त्रासयम् साम् महाचोम् चकार हनुमान् वेगम् तेषु रक्षसु वीर्यवान् तलेनाव्यहलकांश्चित् पादे कांश्चित् परन्तः मुष्टिनाभ्यहलकांश्चित् कांश्चिद् ऊरुभ्यामपरां कविः केचित् तस्य निनादेन तत्रैव पतिताभुवि ततस्तेष्वसन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत् सर्वम् दिशो दशभयाद्धितम् विले दुर्विस्वरम् नागाः निपे दुर्भुविवादिनः भग्ननीडध्वजच्छत्रैः भूश्चकीर्णाभवद्रथैः श्रवतारुधिरेणाथ श्रवञ्ज्योदर्शिता पथी विविधैश्च स्वरैर्गङ्गा सतान् प्रवृद्धान् विहन्त्यराक्षसान् महाबलश्चण्डपराक्रमः कविः युयुत्सुरङ्गे पुनरेव राक्षसैः तमेव वीरोऽभिजगामवर्णम् इत्याशे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षड्चत्वारिंशत् सर्गः हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संमृताकारः चकारमधिमुत्तमान् सविरूपाक्षयूपाक्षो दुर्धरम् चैव राक्षसम् प्रखसम्भासकर्णम् च पञ्चसेनाग्रनायजान् सन्निदेशदशग्रीवः वीरान्नयविशालान् हनुमानयग्रान् वायुवेगसमान्युधिः यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः समाधिरथमातङ्गाः सकविश्वास्यतामिति यथैश्च खलु भाव्यम् स्यात् तमासाद्यवधारयम् कर्म चापि समाधेयम् देशकालव्योधिनम् न ह्यन्तम् कविम् मन्ये कर्मणा प्रतितर्कयन् सर्वदा तन्महद्भूतम्
महाबलेकिरणम् भवेन्द्रेण आसृष्टम् अस्वरथम् तपोबलात् सनागयक्षगन्धर्वाः देवासुरमहर्षयः युष्माभिः सहितैः सर्वैः मया सह विनिर्जिताः तैरवश्यम् विधातव्यम् व्यलेखम् किञ्चिदेव मनः तदेव सन्देहः रसह्यपरिर्यताम् नावमान्यो भवद्भिश्च हरिधीरपराक्रमः दृष्टानि हरयः पूर्वम् मया विपुलविक्रमाः वाली च सह सुग्रीवः जाम्बवांश महाबलः नीलसेनापतिश्चैव ये चान्ये द्विविदादयः नैनम् तेषाम् गतिर्भीमा न तेजो पराक्रमः न मतिर्नवोत्साहो न रूपपरिकल्पनम् महत्सत्त्वमिदम् ज्ञेयम् कविरूपम् व्यवस्थितम् प्रयत्नम् महदास्थाय क्रियतामस्य विग्रहः कामलोकाश्रयस्येन्द्राः ससुरासमानलाः भवतामग्रतस्थातुम् न पर्याप्तारणाभिरे तथापि विनयेन जयमागाक्षदारणे आत्मारक्ष्य प्रयत्नेन युद्धसिद्धिर्चलः ते स्वामि वचनम् सर्वे प्रतिगृह्य महोदसः समुपे दुर्महावेगाः हुता समतेजसः रथैर्मत्तैश्च मातङ्गैः वाजिभिश्चमहाजवैः शस्त्रैश्च विविधैस्तीक्ष्णैः सर्वैश्चोपचितापैः फलस्तन्दुशुर्वीराः दीप्यमानम् महाकविम् रश्मिमन्दमिलोद्यन्तम् स्वतेजो रश्मिनाविलम् तोरणशतम् महोदाहम् महाशतम् महाबलम् महाबलिम् महावेगम् महाकायम् महाबलम् तम् सर्वीक्ष्यैव ते सर्वे दिक्षु सर्वास्वमस्थिताः तैस्तैर्प्रहरणे धीमैः अभिवेशुस्तरस्तरः तस्य पञ्चाविशास्तीक्ष्णाः शिरास्तीतमुखाशराः शिरस्य उत्तलपत्राः दुर्धरेण विलापिताः सरैः पञ्चभिराविधः शरैः शिरशिरानरः उत्पवादनरथम् व्योम्नि दिशो दिशमिनावयन् ततस्तु दुर्धरो वीरः सरथः सज्जकार्मुकः किरन् शतशतैस्तीक्ष्णैः अभिवेदे महाबलः सकविर्वाटयामास तम् व्योन्निशरवर्षणम् वृष्टिमन्दम् पयोदान्ते पयोदमिवमारुतः अद्यमानस्ततस्तेन दुर्धरेणायात्मजः चकारकलम् भूयः व्यवर्धत च वेगवान् सदूरम् सहसोत्पत्य दुर्धरस्य रथे हरिः निपवागमहावेगः विद्युद्राशिर्गिराविव ततः समभिलाष्टाश्रम् रथम् भग्नाक्षकूपलम् विहाय यन्यपतद्भूमौ दुर्धरस्तक्ष्णजीवितः त्वम् विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितम् भुवि सञ्जातरोषौ दुर्धर्षौ उत्पेतकुरमिन्द्रमौ सदाभ्याम् सहसोत्पत्य विष्ठितो विपरे परे मुद्गराभ्याम् महाबाहो वक्षस्य विहतः कविः
tayor vegam tayor vegam vinihatya mahavagaha nivapata punathumau suvarna samikrataha sasadarukshanasadya tavutpatya chavaraha tavukhoraksha saupiraru jakharapavaratmanah tatastam srihatanyakva vaharenanasya amitvedevahavegaha prasahya prakhaso harim bhasakarnascha sangradhaha shulamataya virjavan elatakavishardulam elasinamavastidanam Pattishena Siddhartena Prakasa Pratyayo Vajaj Bhavakarnasya Shulena Rakshasa Kavisattamam Satabhyam Vikshatair Dhatraih Asruddhikdha Tanuruha Abhavatvara Krutha Bhalasurya Samaprabhaha Sabutpatya Gireshungam Sarvabhyalapadapam Jagarahaduvan Vigaha Rakshasaukapikunjaraha Tatasteshvavasanneshu Senapatishupanchasu Balalandalavaseshancha Nashayamasasaharaha Ashtirashvankajair Nagan Yodhair Yodhanathair Yodhan Sakabirnasayamasa Sahasrakshayivahusan Hatair Nagaishchara Nagaih Vaknakshayishcha Mahalathaih Hatayishchara Akshasayir Bhumih Uddhavarkhasamandalah Talakkavishtam Dhajani Padindrane Nihatya Viraan Savaan Savaan Samiksya Virah Parigrihya Toranam Krudakshanah Kala Iva Prajakshaye Ityashe Srimad Ramayane Adikavye Sundarakande Shachatvarimshah Sargah Atha Srimad Ramayane Adikavye Sundarakande Saptajatvarimshah Sargah Senapatir Manjasatupramavitan Hanumatasamucharam Samahanan Samiksya Raja Samaroddhatonmukham Kumarakshamra Samaikshatagradah Sadasya Drishtyarpana Samprachoditah Pratapavan Kanchana Chitrakamukah Samutpamalata Sadasya Diritah Dvijati Mukhye Harvishepa Pavakah Tato Mahatpala Divakara Prabham Pradatta Jambunata Jala Santatam Pradham Samasthaya Yayau Samiryavan Mahahalintam Pratimairu Darshavah Tatastapa Sangrahanchaya Arjitam Pradatta Jambunata Jala Shobhitam Patakinam Ratna Vibhushitatvajam Manojavashtrashtravareshuyojitam Surasuradrishyamasangacharinam Raviprabham yomacharam samahitam Satunamashtasinibaddhabandhuram Yatakramaveshitashaktitomaram Virajamanam daripurnahastuna Sahemabhan nashashisuryavarchasa Divakarabhandathamasthitastatah Zanirjakamamaratulyavikramah Sapurayankhanjamahinjasachala Turangamadangamaharathasvanaih Balai
samedai sahito ranasthiram samatthamasina upagamadgavim satam samasadya harim harikshanah yugantakalagnimiva prajakshaye avasthiram vispilajata sambhanah samaikshatakshu bahumanadakshuta sadasya vegan jagavir mahatmanah parakraman charishubhavhivatmajah vidharayan sanjavalan mahabalah hirakshaye surya iva vivarthale sajatamanyam prasamikshya vikramam sthiram sthitas sanyati durmivaranam samahidatma hanumantamahave prachodayamasa sharestri vishitai tadakavindam rasamikshya garmidam jidashramam shatru paradayorjidam avaikshatakshya samudirna manasa sabhanamahe prakrihitakarmukaha saheva nishkandaka charukundalaha samasa sadashwarakramakavim tayor bahuva pradivasamagamaha surasuranamavisambhramapralaha rasabhumihirnalatapahanuman bavodalayayu pradajalajasalaha kaveh kumarasya chaleekshya sanyugam nanatajatyodhudhishcha chukshudhe tatas samira sumukhan patantrinaha suvanna bhungkhan savishani boragan samadhi sanyoga vimoksha tatpalit charana khatrin kati urdhya pavalit samishyarem urdhya samam nipatitai kshalam navruddhikta vivyuddha lochanaha Nabodhikāritya-nivaśyaraṁśumār Vyāda-dhāritya-nivaṁśumārikah Tadassa-vingārita-mandri-sattamah Samikṣya-tam-rāja-varātma-yamrani Udakra-jitra-yudha-jitra-kārmukam Jaharśa-tāpūrya-tacāhamon-mukah Samandharagrasthayivamshumarikah Vivruddhakopovaravirya-sanyutah Kumaramaksham savalam savahanam Dadahetraghimarejivisitah Tadassavanasanajitragarmukah Sharapravarshoyudhirakshasambudah Sharanmunochashuharishwarachale Valahako vrishtinivachaluttame Tadakavishtamranachandavikram Vivirthatirjovaravirya-sanyugam Kumaramakshamrasamikshya-sanyuge Nanavaharshadghanatulyavikramah Savalabhavakyudhivirya-darpitah Pravirthanyoh shakarajopamekshanah Samasasadapradimangavimrani Gajamahakupamivarudandrunai Satenapanai prasabhandipatitai Chakaranadandharanadamishvanah Samutpatatashunabhasamarutih Bhujolivikshepanatovarajanah Samutpatantam samamitramatbali Sarakshasanam pravarapratapavan Rahirahishreshthadahakkiranchari Vayodhashayramivashmarushtirih Satancharam stasya harimimokshayan Chajaravirapathilayusevite Sharantare maruvavati nishpatan Manojavasayyati chandavikramah Tamaktavanasanamahavonmukham Khamasranandam vichikai sharottamai
अवेक्षताक्षं बहुमान चक्षुषा जगाव चिन्तां समारुदात्मजः तदशरीर भिन्न भुजान्तर कविः कुमारवीरेण महात्मनान् महाभूता कर्म विशेष तत्त्वविद् विचिन्तयामास गणेन पराक्रमम् आबालवत्तालदिवाकरप्रभः करोत्ययम् कर्म महान् महाबलः न चास्य सर्वाः कर्मशोभिनः प्रमापणे मे मतिरत्र जायते अयम् महात्मा च महांश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयम् कर्म गुणोदयादयम् सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साह विवृद्धमानसः समीक्षते माम् प्रमुखागतस्थितः पराक्रमो यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रकामिनः न खल्वयम् नाभिभवेदुपेक्षितः पराक्रमो यस्य रणे विवर्धते प्रमापणम् एव ममास्य रोचते न वर्धमानोऽग्निरुपेक्षितुम् क्षमः इति प्रवेगम् तु परस्य तर्कयन् स्वकर्मयोगम् च विहाय वीर्यवान् चकारवेगम् तु महाबलस्तदा मतिम् च चक्रेऽस्य वधे महागमिः सदस्यता नष्टः यान्मः जवान् समाहितान् भारसहान् विवर्तने जघानवीरः पथि वायुसेविते तव प्रहारैः पवनात्मजक्रमिः ततस्थलेनाभिहतो महारथः सदस्य पिङ्गाधिपमन्त्रीर्जितः सर्वग्ननीरः परिमुक्तकूपनः पपातभूमौ हतवाजिरम्बरात् सतम् परित्यज्य महारथोरथम् सकार्मुः खड्गधरः खमुत्पतन् तपोभियोगादृशिशुक्रवीर्यवान् विहाय देहम् मरुताभिपालयम् ततः कविस्तम् विदरन्दाम्बरे पतति राजानिरसिद्धसेविते समेत्यजम् मारुततुल्यविक्रमः क्रमेण जग्राहसवायोर्दृढम् सदन्तसारविध्यसहस्रशः कविः महोदयम् कृत्य इवाण्डदेश्वरः मुमोदयेयाद्विदृतुल्यविक्रमः महीतले संयतिवानरोत्तमः स भग्नबाहूर्गणेशिलोचनः शरन्न शृङ्गर्महिलास्तिलोचनः स भग्नसन्निप्रवीणबन्धनः हरक्षिगौ वायुसेनराक्षसः महाकविर्भूमितले निलीव्यदम् चकाररक्षो विपदेर्महद्भयम् महर्षिभिश्चक्रतरैर्महाव्रतैः समेत्य भूतैश्च सदक्षपन्नकैः सुरैश्च सेन्द्रैर्भृशजातविस्मयैः हरे कुमारे सविर्निरीक्षितः निहत्यदम् अर्जितोपमप्रभम् कुमारलक्षम् क्षतोपमेक्षणम् तमेव वैयोभिजगामभोजनम् कृतक्षणः कालयो प्रजाक्षये इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तचत्वारि